अभिवादये अहमस्मि गवीश द्विवेदी यत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। प्रधानमन्त्री अद्य नागरिकोड्डयन विभागीये द्वितीयैशिया प्रशान्त मन्त्रिस्तरीय सम्मेलने सहभागं कुर्यात्। दिल्ली घोषणापत्रम् अङ्गीकर्तुम् असौ सदस्य देशान् निवेदयेत्। हरियाणा राज्ये नामाङ्कनाय निर्धारिते अन्तिमे दिने अद्य भाजपादलीयाः 26 प्रत्याशिनः कुर्युः नामाङ्कनं। दलेन इतोपि प्रत्याशित्रयम् उद्घोषितम्। सर्वेषु 90 आसनेषु प्रत्याशिनां नामानि प्रकाशितानि। तत्रैव कांग्रेस दलेन 40 प्रत्याशिनाम् अथ आम आदमी पार्टी इति दलेन 19 प्रत्याशिनां नामानि उद्घोषितानि। जम्मूकश्मीरे अपि तृतीयाय अन्तिमाय च चरणाय नामाङ्कनं भवेत्। 40 विधानसभासनेभ्यः अक्टोबर मासस्य प्रथमे दिनाङ्के भविष्यति मतदानम्। जोधपुरे ऐषमः तरङ्गशक्तियुद्धाभ्यासः प्रवर्तमानः। रक्षामन्त्री राजनाथ सिंह कुर्यात् रक्षा विमानन प्रदर्शन्याः IDAX-24 इत्येतस्याः उद्घाटनम्। विदेशमन्त्री डॉ एस जयशंकरः त्रिदेशानां यात्रायाः अन्तिमचरणे अद्य प्राप्नुयात् स्विट्जरलैंड देशं। जिनेवा इत्यत्र अन्ताराष्ट्रियसङ्घटनानां प्रमुखैः सह कुर्यात् मेलनम्। अंडर-19 इत्येतस्मिन् आयुवर्गे महिला T20 एशिया कप इत्येतस्याः प्रतियोगितायाः भवेत् आरम्भः। एशिया क्रिकेट परिषदा स्वीये कार्यकारी मंडलीय उपवेशने स्वीकृतः महत्वपूर्ण निर्णयः। आगामिषु 3 दिनेषु ऋतोः कारणेन समस्याः भवेयुः यथावत्। 19 राज्येषु कुत्रचित् अधिकवृष्टेः कुत्रचित् च अत्यधिकवृष्टेः अस्ति संचेतना। दिल्ल्याम् अनेकेषु स्थानेषु वृष्टिः। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अद्य नागरिक विमानन सम्बद्धे आयोज्यमाने द्वितीयैशिया प्रशान्त मन्त्रिस्तरीये सम्मेलने सहभागितां समाचरेत्। नवदिल्ली स्थिते भारतमण्डपम् इत्यत्र आयोज्यमाने एतस्मिन् सम्मेलने प्रधानमन्त्री मोदी सदस्य देशान् दिल्ली घोषणापत्रस्य अनुकरणार्थम् उद्घोषं कुर्यात्। ध्येयं यत् एतत् दिल्ली घोषणापत्रं विमाननक्षेत्रं नवोत्कर्षतां प्रापयितुम् एकं दूरदर्शि प्रारूपं प्रस्तौति। नागरिक विमानन मन्त्री राममोहन नायडू इत्येषः एशिया प्रशान्त मन्त्रिस्तरीय सम्मेलनस्य अध्यक्षत्वेन चितः अस्ति। यो हि गतदिने उक्तवान् यत् सम्मेलनस्य उद्घाटनं कृतवान्। तावत् नागरिक विमानन मन्त्री सविशेषं कथितवान् यत् भारतस्य लक्ष्यं 25,200 यावत् विमाननकार्यबले महिलानां सहभागिता 25% भवेत् इति। हरियाणा राज्ये विधानसभा निर्वाचनाय प्रवर्तमानायाः नामाङ्कन प्रपूर्तिप्रक्रियायाः अद्य अन्तिमं दिनमस्ति। नामाङ्कनपत्राणाम् अन्वीक्षणं श्वः भविष्यति। तावत् सेप्टेम्बर मासस्य 16 दिनाङ्कं यावत् प्रत्याशिनः स्वीयं नाम प्रत्यावर्तनं कर्तुं शक्ष्यन्ति। हरियाणा विधानसभा निर्वाचनमुद्दिश्य अद्य भाजपेति दलस्य 26 प्रत्याशिनः नामाङ्कनं कुर्युः। अत्रान्तरे भाजपेति दलेन तत्र सकलेभ्यः अपि 90 आसनेभ्यः प्रत्याशिनां नामानि घोषितानि सन्ति। तावत् कांग्रेस दलेन साम्प्रतं यावत् 40 प्रत्याशि समन्विता सूचिः एव प्रकाशिता अस्ति। अवधेयं यत् हरियाणा राज्ये अक्टोबर मासस्य 5 दिनाङ्के एकस्मिन् एव चरणे निर्वाचनं भवेत्। एतदर्थं सकलानि अपि दलानि प्रचारकार्ये संलग्नानि सन्ति। हरियाणा निर्वाचन सम्बद्धः उत्साहः शनैः प्रवर्धमानः अस्ति। ह्यः कांग्रेस दलस्य वरिष्ठनेता अथ प्राक्तनः मुख्यमन्त्री भूपेन्द्र सिंह हुड्डा इत्यसौ निर्वाचनपरं नामाङ्कनपत्रं प्रपूरितवान्। गढ़ी सांपला किलोई इत्याख्यासनात् हुड्डा इत्यसौ स्पर्धते।
पूर्वमुख्यमन्त्रिणः प्रत्याशित्वं हरियाणाराज्यस्य राजनीतिपरं वातावरणम् आधिक्येन उद्दीपयति। नामाङ्कनक्रमे तस्य पुत्रः सांसदः च दीपेन्द्र हुड्डा इत्यसौ अपि तत्समीपे एव आसीत्। नामाङ्कनप्रपूरणात् पूर्वं हुड्डा इत्यसौ स्वसमर्थकैः दलीयैः कार्यकर्तृभिश्च सह निर्वाचनरणनीतिविषये चर्चां कृतवान्। हरियाणाराज्यस्य जुलाना विधानसभासनात् कांग्रेसदलपक्षतः प्रत्याशिनीभूता विनेश फोगाट इत्यसौ कांग्रेसदलीयसांसद दीपेन्द्र हुड्डा इत्यस्य उपस्थित्यां स्वनामाङ्कनपत्रं प्रपूरितवती। तावत् हरियाणा विधानसभा निर्वाचनार्थम् आम आदमी पार्टी दलेन 19 प्रत्याशी समन्विता स्वीया षष्ठसूचिः प्रकाशिता। एतदनुकालतः ओपी गुज्जरः, पंचकुलातः प्रेमगर्गः, अम्बालानगरात् केतन शर्मा, पानीपतनगरतः ऋतुः अरोड़ा, जीन्दस्थलात् वजीरसिंहः अथ अन्ये अपि प्रत्याशिनः निर्वाचने स्पर्धन्ते। अत्र क्रमे इंडियन नेशनल लोकदलेन अपि हरियाणा विधानसभा निर्वाचनार्थं गतदिने 11 प्रत्याशिनां नाम्नाम् उद्घोषणा कृता। भारतीया वायुसेना जोधपुरे बृहत्तम युद्धाभ्यासेषु अन्यतमं तरङ्गशक्ति 24 इत्येतम् अद्य प्रभृति आयोजयति। एतेन सममेव वायुसेना भारतरक्षाविमानन प्रदर्शनीं IDAX-24 इत्यपि समायोजयति, यस्याः उद्घाटनं रक्षामन्त्री राजनाथसिंहः अद्य कुर्यात्। अस्य मासस्य 14 दिनाङ्कं यावत् आयोजयिष्यमाणायाम् एतस्यां प्रदर्शिन्यां विभिन्नोत्पादैः प्रविधिभिः सममेव रक्षोद्योगस्य अपि सहभागिता भविष्यति। अत्र मित्रदेशाः अथ भारतीयदर्शकाः रक्षानुसंधान विकास संघटन नवीनोद्यमसहितेन भारतीय विमाननोद्योगेन सम्बद्धैः प्रतिभागिभिः समं मेलनस्य अवसरं प्राप्स्यन्ति। IDAX इति एतस्याः प्रदर्शन्याः लक्ष्यं तरङ्गशक्ति इति युद्धाभ्यासे भारतीय विमाननोद्योगजगति स्वदेशस्थस्य कौशलस्य प्रदर्शनमस्ति। विदेशमन्त्री डॉक्टर एस जयशंकरः अद्य द्विदिनात्मिकीं यात्रामुद्दिश्य स्विट्जरलैंड देशं गच्छति। एतत् सौदी अरब, जर्मनी, स्विट्जरलैंड देशानां यात्रायाः तदीयं तृतीयम् अन्तिमं च चरणमस्ति। तत्र स्विट्जरलैंड देशस्थे जिनेवा इति स्थले विदेशमन्त्री तैः अन्ताराष्ट्रियसङ्घटनप्रमुखैः अथ प्रतिनिधिभिः समं मेलनं समाचरिष्यति, यैः समं भारतं सक्रियतया संयुक्तमस्ति। ध्येयं यत् जिनेवा इति नगरे प्रभूतसंख्यायां संयुक्तराष्ट्रनिकायः अथ अन्यानि सङ्घटनानि सन्ति। तावत् विदेशमन्त्री द्वयोः देशयोः मध्ये सम्बन्धानां सुदृढीकरणाय स्विट्जरलैंड देशस्य विदेशमन्त्रिणम् अपि मिलिष्यति। अखिल भारतीय प्रबंधन संघस्य 51तमे राष्ट्रीय प्रबंधनाधिवेशने मुख्यातिथित्वेन केन्द्रीय संचारमन्त्री ज्योतिरादित्य सिंधिया इत्यसौ सम्मिलितः जातः। एतस्मिन् अवसरे असौ प्रधानमन्त्रिणः नरेन्द्रमोदिनः नेतृत्वं प्रशंसितवान्। असौ उक्तवान् यत् अद्यतनं परिवर्तमानं भारतं प्रत्येकक्षेत्रे तीव्रगत्या प्रगतिं करोति। तत्र प्रविधेः, अर्थव्यवस्थायाः च क्षेत्रयोः अपि भारतस्थितिः दृढा जाता अस्ति, यदीयोत्कृष्टतां सम्पूर्णविश्वं स्वीकरोति। India today is the second largest producer of mobile phones in the world. We have tripled the number of kilometers that we build of highways per day, from 11 to 33 kilometers. We have raised 25 crore of our people, our brothers and sisters, from poverty. Under the Ayushman Card Yojana, 28.5 crore people today have health insurance cover of up to 5 lakh rupees per annum. 10 crore of our sisters and mothers who are covered under Ujjwala Yojana. And all of this has not happened in 75 years. भाजपा इत्येतत् दलीयः प्रवक्ता सुधांशु त्रिवेदी राहुल गांधी वक्तव्यमालक्ष्य तस्य भर्त्सनां विहितवान्। असौ एतं विषयं गम्भीरं विचारणीयं च वर्णितवान्। असौ उक्तवान् यत् राहुल गांधी विपक्षस्य प्रथमः नेता अस्ति यः भारतविरोधी इत्येवं
घोषितं सांसदं सम्मिलितवान्। सुधांशु त्रिवेदी अवदत् भारतस्य संसदि यत् आक्रमणं जातम् उच्चतमन्यायालयेन तत् दुर्लभापराधेषु दुर्लभतमम् इति वर्णितं, परन्तु राहुल गान्धी अफजल गुरु इत्यस्य प्राणदण्डस्य विरोधं कुर्वन् आसीत्। तेन एतदपि उक्तं यत् राहुल गान्धी भाजपा इत्येतत् दलं प्रति स्वद्वेषभावं प्रकटयितुं शक्नोति, परन्तु भारतीयसंस्कृतेः विरुद्धम् अपशब्दानां प्रयोगः तु सर्वथा अनुचितः अस्ति। आपको भाजपा से नफरत हो सकती है, प्रधानमंत्री श्री नरेंद्र मोदी से आपके मन में गिलानी, हिकारत, इंफीरियरिटी कॉम्प्लेक्स हो सकती है। भारतीय संस्कृति के प्रति अपशब्दों का आप प्रयोग क्यों करते हैं? चलिए, आपने भारतीय संस्कृति के बारे में, भारतीय समाज के बारे में कभी 4 अच्छे शब्द बोले हो, 4 अच्छे वाक्य? आप सारे लोग हैं, मैं आपसे पूछना चाहता हूं, बताइए। आप ऐलान उमर से मिलते हैं, मैं पूछना चाहता हूं, भारत के समर्थक कितने सांसदों से आप मिले? केंद्रीय वाणिज्योद्योग मंत्री पीयूष गोयलः टेक्सस इत्यत्र राहुल गान्धी विहित वक्तव्यस्य घोर निन्दां कृतवान्। असौ उक्तवान् यत् राहुल गान्धी विदेशेषु गत्वा प्रशासनस्य निन्दाम् एव न करोति, अपितु भारतस्य हितं नाशयति इति। पीयूष गोयलः तत्र एतदपि उक्तवान् यत् कांग्रेस दलं भारतस्य अल्पसंख्यकसमुदायस्य सुरक्षाविषये प्रश्नान् उत्थापयति, एवं वस्तुतः देशस्य देशवासिनां च अपमानः जायते इति। पश्चिम बंगाल राज्यस्य आर्जिकर इत्याख्य चिकित्सालये जाताभ्यां दुष्कर्म हत्या प्रकरणाभ्यां संबद्धायाः पीडितायाः पिता जनसञ्चारमाध्यमजातं सम्प्रयुज्य स्वपीडां प्रकटितवान्। असौ उक्तवान् यत् एतस्मिन् विषये पश्चिम बंगाल राज्यस्य मुख्यमन्त्रिपदासीनायाः ममता बनर्जी इत्येतस्याः मनोवृत्तिमालक्ष्य असन्तुष्टः अस्मि। तेन उक्तं यत् राज्ये कश्चन अपि जनः पीडितां हि मत्पुत्रीं स्वपुत्रीत्वेन स्वीकृत्य सर्वात्मना दुर्गापूजनं न कुर्यात् इति। एशिया क्रिकेट परिषदा स्वीये कार्यकारी मण्डलीये उपवेशने महत्वपूर्णः निर्णयः कृतं गतः यत् अंडर 19 इत्येतस्मिन् वर्गे महिला T20 एशिया कप इत्येतस्याः प्रतियोगितायाः आयोजनं भविष्यति। एशिया क्रिकेट परिषदः अध्यक्षः जयशाह इत्येषः उक्त प्रतियोगितायाः समारम्भाय घोषणां कृतवान्। ऋतुविज्ञान विभागेन सञ्चेतना प्रकाशिता अस्ति यत् आगामिषु 3 दिनेषु ऋतोः कारणेन समस्याः यथावत् भवेयुः। अत्रान्तरे तावत् दिल्लीं समेत्य 19 राज्येषु कुत्रचित् अधिकवृष्टेः कुत्रचित् च अत्यधिकवृष्टेः सञ्चेतना ऋतुविज्ञान विभागेन प्रकाशिता अस्ति। एतत् हि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन् मङ्गलं भूयात्।